नारायणीयं दशकं 24 श्लोकास् 6 to 10। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेत तनये भवद्भक्तिं वर्याम् अभिगतति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् अधोपायानस्मिन् व्यतनुत भवत्पादशरणे अदितेषु श्रेष्ठं किमिति परिपृष्ठेत तनये भवद्भक्तिर्वर्याम् अभिगतति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टः अपि अनशनगराहारविधुतः गिरीन्द्रावक्षिप्तः अपि अहः परमात्मन्नै विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडाम् अभजत् सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत् ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरोक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्
ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरोक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमसिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राहैणं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राहैणं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्दे स्म स्तम्भं चलितकरवालो धितिसुतः अतः पश्चात् विष्णो न हि वदितुम् ईशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् अरे क्वासौ सकलजगतात्मा हरिरिति प्रभिन्दे स्म स्तम्भं चलितकरवालो धितिसुतः अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम 24तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।